ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 24 श्लोका 3। निहन्तुं त्वां भूयः निहन्तुं त्वां भूयः तव पदम् अवाप्तस्य च रिपोः निहन्तुं त्वां भूयस्तव पदमवाप्तस्य च रिपोः निहन्तुं त्वां भूयः तव पदमवाप्तस्य च रिपोः बहिर्दृष्टेः अन्तर्दधित बहिर्दृष्टेरन्तर्दधित हृदये सूक्ष्मवपुषा बहिर्दृष्टेरन्तर्दधित हृदये सूक्ष्मवपुषा निहन्तुं त्वां भूयः तव पदमवाप्तस्य च रिपोः बहिर्दृष्टेरन्तर्दधित हृदये सूक्ष्मवपुषा निहन्तुं त्वां भूयस्तव पदमवाप्तस्य च रिपोः बहिर्दृष्टेरन्तर्दधित हृदये सूक्ष्मवपुषा नदन्नुच्चैः तत्र अपि तत्रापि अखिलभुवन अन्ते च मृगयन् नदन् उच्चै तत्रापि अखिलभुवनान्ते च मृगयन् नदन्नुच्चैस्तत्राप्यखिलभुवनान्ते च मृगयन् भिया यातं मत्वा स खलु चितकाशी निववृते भिया यातं मत्वा स खलु चितकाशी निववृते नदन्नुच्चैस्तत्रापि अखिलभुवनान्ते च मृगयन् भिया यातं मत्वा स खलु चितकाशी निववृते नदन्नुच्चैस्तत्रापि अखिलभुवनान्ते च मृगयन् भिया यातं मत्वा स खलु चितकाशी निववृते निहन्तुं त्वां भूयः तव पदमवाप्तस्य च रिपोः बहिर्दृष्टेरन्तर्दधितहृदये सूक्ष्मवपुषा नदन्नुच्चैस्तत्रापि अखिलभुवनान्ते च मृगयन् भिया यातं मत्वा स खलु चितकाशी निववृते निहन्तुं त्वां भूयः तव पदमवाप्तस्य च रिपोः बहिर्दृष्टेरन्तर्दधितहृदये सूक्ष्मवपुषा नदन् उच्चैस्तत्रापि अखिलभुवनान्ते च मृगयन् भिया यातं मत्वा स खलु चितकाशी निववृते निहन्तुं त्वां भूयः तव पदमवाप्तस्य च रिपोः बहिर्दृष्टेरन्तर्दधितहृदये सूक्ष्मवपुषा नदन्नुच्चैस्तत्रापि अखिलभुवनान्ते च मृगयन् भिया यातं मत्वा स खलु चितकाशी निववृते निहन्तुं त्वां भूयः तव पदमवाप्तस्य च रिपोः बहिर्दृष्टेरन्तर्दधितहृदये सूक्ष्मवपुषा नदन्नुच्चैस्तत्रापि अखिलभुवनान्ते च मृगयन् भिया यातं मत्वा स खलु चितकाशी निववृते